विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः सशान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नयिनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः हरिः ॐ ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः अर्जुन उवाच ज्यायसी चेत्कर्मणस्ति मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसी मे तदेकं वदनिश्चित्य येन श्रेयोहमाप्नुयां हरिः ओम्